नमस्ते प्रिय प्रेक्षकाः। अत्र कल्याणवर्मणा रचितात् सारावली इति ग्रन्थात् 18 अध्यायात् समुद्धृतः द्वितीयः श्लोकः अहमत्र पठामि, भवन्तः शृण्वन्तु। परकर्मरतो नित्यं बन्धुसूर्द्भिः कृतो विगतसत्त्वः क्लीबेर्यादिज सौख्यं रवीन्दुकुजशुक्रसौम्यश्च। अतः श्लोकस्य सारांशस्य अहं सविशदं विशदीकरोमि, भवन्तः शृण्वन्तु। योगस्मिन् जातः नरः कीदृशः भवति? सः नित्यं परकर्मरतः भवति। अन्यस्य कर्मे अस्य रतिः अस्ति। नित्यं प्रतिदिनम् अस्य स्वभावविशेषः ईदृशः एव। परस्य कर्मे सः तल्परः भवति। परेषां कृते सः अस्य कर्म करोति इत्यर्थः। पुनः सः बन्धुभिः सुहृद्भिः च कृतः विगतसत्त्वश्च भवति। अस्य सत्त्वगुणं नश्यति। स्वबन्धूनां सुहृदां नियन्त्रणे एव वर्तयन् सः अस्य व्यक्तित्व विकासे सः अपर्याप्तः भवति इत्यर्थः। अस्य सत्त्वगुणं नश्यति। पुनः सः क्लीबेर्यादिरति ईदृशरीत्या वर्तमानः सः अस्य सौहृदं क्लीबेर् जनेषु मध्ये एव वर्तते। क्लीबः इत्यस्य क्षिजिड इत्यर्थः। क्लीबेर्यादिरतिं एतादृशेषु जनेषु अस्य रतिः ताल्पर्यं वासना अस्ति। अतः सः समाजात् समूहात् च सः निष्कासितः भवति। अतः एव सः क्लीबैः रतिं याति। नपुंसकैः समं सः सौख्यरतः भवति इत्यर्थः। अत्र अस्मिन् पञ्चग्रहे अतः अत्र पञ्चग्रहयोगः समीचीनरीत्या न आचार्यः ब्रवीति। धन्यवादः।